तान् सर्वान् आपृच्छ्य पौरस्त्यानां पाश्चात्यानां च दृशा अनुसन्धानम् इति विषये यथामति विवरीतुम् उत्साहे। भवतां पाठ्यक्रमस्य ये निर्देशकाः सन्ति ते वैयाकरणाः अपि न केवलं वैयाकरणाः, ते परंपरागत पद्धत्या शास्त्राणि अधीतवन्तः इत्यतः ते स्वयमेव एतत् सर्वं कार्यं सम्पादयितुमपि प्रभवन्ति। उच्यते किल मुण्डे मुण्डे मतिर्भिन्ना तुण्डे तुण्डे सरस्वती इति, तद्वद् तेपि इति विचिन्त्य प्राक्शोध प्रदेशीयानां तत्र विदुषाम् एकत्र आह्वानं भवतु इति विचिन्त्य जातम्। इदानीं पञ्चमे वर्षे वयं स्मः। प्राक्शोध पाठ्यक्रमे अहं तु वर्षचतुष्टयं अवसरं ते यच्छन्तः। प्राच्य वाङ्मये, साहित्ये, भाषायां च तेषां महती अभिरुचिरपि अस्ति, गतिरपि अस्ति। अतः वयं सर्वे तेषां शिष्यतुल्याः भवेम। भवतां पत्रे अनुसन्धानपद्धतिः इति एकं पत्रमस्ति सिलेबस् मध्ये, पाठ्यक्रमे। क्रमशः तत्र शिक्षाशास्त्रिणः अपि स्युः अङ्गुलिगणनीयाः। तेषां तत्र प्रायः अपेक्षा भवेत्। तदानीं तेषामपि कक्षाः भवितुम् अर्हन्ति। श्रूयते खलु मोनाली महोदय? आवाज आ रही है? जी। गूगल मीट में मैडम शेयर, हम स्क्रीन शेयर करेंगे तो ऑटोमेटिकली शेयर हो जाता है। इसमें तो एक प्रॉब्लम है इसमें। नेक्स्ट। अनुसंधानम् इति पदस्य कः अर्थः इति प्रायः सर्वेपि जानन्ति। भवन्तः सर्वेपि किमपि शास्त्रम् अधीत्य समागताः सन्ति इत्यतः शास्त्राध्ययनावसरे, शास्त्रारम्भे यथा अनुबन्धचतुष्टयम् उच्यते अथवा तत्र शास्त्रस्य महत्, तद्वदेव अनुसन्धानविषयकः तत्र विचारः अत्र प्रवर्तते इत्यतः किं नाम अनुसन्धानम् इति ये केऽपि व्याख्यातारः आगमिष्यन्ति अथवा आगताः भविष्यति भवति अभूद्वा यः शब्दः वर्तते सः अत्यन्तं प्रसिद्धः, रूढः वा। अतः किं नाम अनुसन्धानम् इति स्वीकृत्य आदौ तत्र किञ्चित् विचारः क्रियते। आचार्याः ललित कुमार त्रिपाठी वर्याः ते वैयाकरणाः सन्ति।
संस्कृतवाङ्मये तेषां महती गतिः रुचिरपि वर्तते। आधुनिकैः रिसर्च् इति यः शब्दः प्रयुज्यते, यदर्थम् अस्माभिः अनुसन्धानमिति शब्दः प्रयुज्यते, रिसर्च् तथा अनुसन्धानं द्वयोः मध्ये सम्बन्धः अस्ति वा इति कदाचित् जिज्ञासा भवति। तन्नाम रिसर्च् इत्यस्य समानार्थकपदरूपेण वयम् अनुसन्धानम् इत्यस्य प्रयोगं कुर्वन्तः स्मः। परन्तु रिसर्च् इत्यर्थे अनुसन्धानम् इति शब्दः संस्कृतवाङ्मये न मया कुत्रापि दृष्टः। काव्येषु वा शास्त्रेषु वा अनुसन्धानम् इति शब्दः मया नैव श्रुतः अस्मिन्। कदाचित् अनुसन्दधामि इति प्रयोगः क्वचित् गीतायां श्रूयते। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् इति ध्यानश्लोके अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम् इति यः मङ्गलश्लोकः वर्तते, तत्र अनुसन्दधामि त्वाम् अनुसन्दधामि इति प्रयोगः वर्तते। तर्हि भवतीम् आश्रयामि इत्यर्थे तत्र प्रयोगः वर्तते। परन्तु वयम् अनुसन्धानम् इति यत् पदं वर्तते तद् गतानुगतिको लोकः इति नयेन वा वयम् अस्य पदस्य आधिक्येन प्रयोगं कुर्मः। इदं पदं वयम् आधिक्येन उपयुञ्ज्महे। अतः अनुसन्धानम् इति भवतां पाठ्यक्रमे यः शब्दः वर्तते, अनु तथा सम् इत्युपसर्गद्वयपूर्वकात् डुधाय् धारणपोषणयोः इत्यस्मात् धातोः भावे लिट् प्रत्यये कृते च अनुसन्धानम् इति रूपं सिद्ध्यति। वयं जानीमः यथा वयं दर्शनम् इति यः परन्तु फिलोसफी इति यः शब्दः पाश्चात्यानां मतानुसारं तत्र फिलोसफी इत्यनेन किं भविष्यति? इंटेलेक्चुअल जॉय अथवा बौद्धिकानंद प्राप्तिः भविष्यति फिलोसफी इत्यनेन। तत्पदम् अत्यन्तं व्यापकार्थम् अनुसन्धानम् इति पदस्य रिसर्च् इति पदस्य द्वयोः अपि वयं समानार्थकमिति पूर्णरूपेण स्वीकर्तुं न शक्नुमः, तुलनामपि कर्तुं न शक्नुमः। परन्तु एकैकस्य पदस्य अनुसन्धाता चिन्तयति, विचारयति, मननं करोति, दीर्घालोचनां करोति इति वक्तुं शक्यते। नेक्स्ट स्लाइड। अन्वेषणं संशोधनं क्षेत्रे संस्कृतानुसन्धान क्षेत्रे प्रसिद्धाः सन्ति। तान् सर्वान् शब्दान् स्वीकृत्य तानि सर्वाणि पदानि स्वीकृत्य क्रमशः वयं चिन्तनं कुर्मः। अनन्तरं वयं चर्चामपि कर्तुं शक्नुमः किमर्थम् इदं पदं भवितुं नार्हति अथवा किमर्थम् इदमेव पदम् आधिक्येन प्रयुज्यते इति भवन्तः स्वतः अपि विज्ञातुं प्रभवन्ति। अनुशीलनम् इत्यपि प्रयोगः वर्तते। अनुक्षणं शीलनम् अनुशीलनम् इति कथ्यते। अनुक्षणम् अभ्यासः इत्यर्थः। सामान्यतः वेदाध्ययनावसरे अनुक्षणं वेदाभ्यासः इति उच्यते किल। तर्हि वेदस्य अध्ययनावसरे इति न, सर्वत्र शास्त्राध्ययनावसरेपि अनुशीलनस्य आवश्यकता भवति। अभ्यासाभावे अनभ्यासे विषं विद्या इति उच्यते खलु। अतः अनुशीलनं नाम पौनःपुन्येन अभ्यासः इति। तर्हि
एकं विषयं स्वीकृत्य रिसर्च स्कॉलर अथवा शोधाध्येता अथवा अनुसंधाता परिशीलनं किमपि नूतनं तथ्यम् अथवा नूतनं विचारं सह प्रकटीकर्तुं प्रस्तुतीकर्तुं प्रभवति। तर्हि अनुशीलनम् इति यत् पदम् अस्ति तस्य पदस्य कश्चन संकीर्णः अर्थः वर्तते एव। अनुशीलनस्य आवश्यकता शोधाध्येतॄणां कृते अपेक्षते एव। अतः अनुशीलनमपि भवति। अनुशीलनम् इत्युक्ते पौनःपुन्येन अभ्यासः, अनुक्षणं शीलनम् अभ्यासः इति उच्यते। अग्रे नेक्स्ट मैडम। अनुशासनम्। तत्र अनुशासनम् इत्यपि प्रयोगः वर्तते। अनुशासनं नाम शास्त्रम् इत्येव उच्यते। अनुशासनम् इति पदं स्वीकृत्य आचार्याः प्रायः घण्टाद्वयं न एकं दिनं वक्तुं शक्नुवन्ति। अथ शब्दानुशासनम् इत्येव आरम्भः भवति। पीछे मैडम अनुशासनं वहीं पर रहिए। अनु इत्युपसर्गपूर्वकात् शासु अनुशिष्टौ इति धातोः भावे ल्युट् प्रत्यये कृते अनुशासनम् इति रूपं सिद्ध्यति। तत्र वयम् इदानीं संस्कृतेन व्यवहरामः। तर्हि संस्कृतभाषायाः बैकबोन इति यदुच्यते कशेरु स्थानीयं किम् इत्युक्ते व्याकरणम् अथवा शब्दानुशासनं। व्याकरणानुशासनेन सम्यक् संस्कृतं भवति अस्माकं संस्कृतम्, अस्माकं संस्कृतभाषा। अतः अनुशासनम् इति इत्यस्य शास्त्रम् इत्यपि अर्थः वर्तते। अनुशासनम् इति पदस्य शास्त्रम् इति। अनुशासनं नाम आज्ञा इत्यपि उच्यते। तत्र शास्त्रम् इत्यत्र प्रयोगे शास्त्रम् इति पदस्य अर्थः उच्यते शासनात् शंसनात् शास्त्रम्, शास्त्रम् इत्यभिधीयते इति उच्यते किल। तत्र वेदादीनां शासनत्वं कथं सत्यं वद धर्मं चर इति शास्ति। वेदः तस्मान् शास्ति। तर्हि अनुशासनम् अनुशासिता इति प्रयोगः अपि अस्ति। टीचर् इत्यर्थे अथवा वेदशिक्षकाणां प्राचीनकाले ये शिक्षकाः आसन्, गुरवः आसन्, तेषां कृते अनुशासिता अनुशासित्री इत्यपि प्रयोगः पूर्वमासीत्। तर्हि अनुशासनम् इति प्रयोगः शास्त्रेषु वर्तते। नामलिंग शब्दानुशासनम् इत्यादयः प्रयोगाः बहुत्र तत्र शास्त्रेषु श्रूयन्ते दृश्यन्ते च। नेक्स्ट मैडम। परिशीलनम्। परि इत्युपसर्गपूर्वकात् शील समाधौ इति धातोः ल्युट् प्रत्यये कृते परिशीलनम् इति प्रयोगः वर्तते। अनुसन्धानम्, प्रयोगः वर्तते। नास्ति वा? न श्रुतं, किञ्चित् कट् अभवत्। इदानीं इदानीं श्रूयते इति मन्ये भवताम्। मम नेट् वा भवतः नेट् वा इति आवाम् उभावपि गहनारण्ये घनान्धकारे स्वः। तर्हि कमपि अन्यं जनान्तरं पृच्छामि। चन्दन कुमार पाठक इति कश्चन अस्ति किल, कः सः न ज्ञायते। श्रूयते वा? ऐश्वर्या अस्ति, ऐश्वर्या, अजय कुमार। हरि ओम् आचार्य, न श्रूयते। इदानीं श्रूयते वा न वा? मध्ये बहुव्यवधानं भवति, शब्देषु बहुव्यवधानं भवति। एवं वा?
चिन्ता मास्तु, किञ्चित् व्यवधानं जायते तथापि अवगन्तुं शक्यते, भवान् वदतु। अस्तु। शब्दः श्रुतः अर्थो न ज्ञातः इति स्थितिः, अथवा शब्दः न श्रुतः अर्थः ज्ञातः इति वा। अस्तु, आचार्याणाम् आदेशः, तदनुरोधेन अस्तु। परिशीलनम् इति प्रयोगः वर्तते। सम्यक् अवलोकनं, सुविमर्शीकरणं, सुविचारस्य प्रतिपादनम् इति। परिशीलनम् इति प्रयोगः यः वर्तते, यः शब्दः वर्तते, तस्यापि शब्दस्य अथवा परिशीलनस्य कार्यं शोधाध्येता वा अनुसन्धाता वा अवश्यं करोति। पुनश्च स्वस्य अनुसन्धानप्रबन्धस्य अन्ते सः परिशीलितानां तथ्यानां, ग्रन्थानां वा पुस्तकानां वा उल्लेखं सः अवश्यं करिष्यति। प्रत्येकमपि अध्यायस्य अन्तेपि तेन उल्लेखः क्रियते, इमे ग्रन्थाः अथवा इमानि पुस्तकानि मया परिशीलितानि इति। सर्वान्ते तु परिशीलितग्रन्थानां सूची अपि तेन देया भवति। तर्हि अनुसन्धानकर्मणि अथवा अनुसन्धान कार्ये अथवा प्रबन्धनिर्माणावसरे परिशीलनस्यापि महन् महत्त्वं वर्तते। परिशीलनमपि कर्तव्यमेव। तर्हि परिशीलनम् इति शब्दः अपि अस्मिन् क्षेत्रे, अनुसन्धानक्षेत्रे प्रसिद्धमेव वर्तते। नेक्स्ट, समीक्षणं। तत्र विहङ्गवीक्षणम् इति उच्यते किल। समीक्षणं, विहङ्गवीक्षणम्, अवलोकनं, सिंहावलोकनं, विहङ्गावलोकनम् एवम् उच्यते किल। समीक्षणम् इति प्रयोगः अपि तत्र वर्तते। सम् इत्युपसर्गपूर्वकात् ईक्षदर्शने धातोः लिट् प्रत्यये कृते समीक्षणम् इति पदं सिद्ध्यति। सम्यक् ईक्षणं, समीक्षणम्। अस्माभिः समीक्षणं कस्य, सम्यक् ईक्षणं कस्य क्रियते इत्युक्ते शास्त्रस्य तेन एकेन शास्त्रेण सम्बद्धस्य एकस्य ग्रन्थस्यापि न तद्ग्रन्थान्तर्गतस्य एकस्य विषयस्य सम्यक् ईक्षणम् अस्माभिः कर्तुं शक्यते। सम्पूर्णस्य शास्त्रस्य ईक्षणं कृत्वा न कोऽपि एतावत्पर्यन्तं शोधप्रबन्धं लेखितुं न शक्तः इति अहं चिन्तयामि। न शक्यमिह नाट्यस्य गन्तुं मन्तं कथञ्चन, तस्मात् बहुत्वात् ज्ञानानां शिल्पानां चाप्यनन्ततः इति भरतमुनिः। अतः समीक्षणस्य आवश्यकता वयं अनुभवामः। आङ्ग्लभाषायां रिव्यू इति प्रयोगः वर्तते। केचन हिंदी पुस्तकेष्वपि अहं दृष्टवान्, विमर्शनात्मकमध्ययनं, क्रिटिकल स्टडी इत्यर्थेपि रिव्यू, समीक्षात्मकम् अध्ययनम् इत्यस्य पदस्य प्रयोगं कुर्वन्ति। तर्हि समीक्षात्मकम् अध्ययनम् इति कश्चन भागः अथवा कश्चन विषयः अग्रेपि वर्तते एव। तदानीं वयं तद्विषये चर्चां कुर्मः। पाठस्य समीक्षणं, ग्रन्थस्य समीक्षणम् एवं भवति। वयं लोकव्यवहारे पश्यामः, चलनचित्रसमीक्षणम् इत्यपि भवति। तर्हि सः किं करोति, सम्पूर्णस्यापि विचारस्य समीक्षणं करोति। समीक्षणं कृत्वा सः धनात्मकं वा ऋणात्मकं वा विचारम् उपस्थापयति तद्विषये। यद्विषये तेन ईक्षणं कृतं, सम्यक् ईक्षणं कृतं, तद्विषये सः धनात्मकरूपेण वा ऋणात्मकरूपेण वा प्रस्तुतीकरणं करोति। विमर्शे तु प्रत्येकमपि खण्डम् आश्रित्य गुणदोषाणां विमर्शनं क्रियते। अतः समीक्षणं विमर्शात् भिद्यते। श्रूयते खलु? हरि ओम्। सर, इदानीं सम्यक् श्रूयते सर। सम्यक् श्रूयते किल? मम वीडियो आफ् अस्ति खलु? आन् अस्ति, तथापि श्रूयते सम्यक्। इदानीं आफ् करोमि वा आन् एव भवति वा? चिन्ता नास्ति, कथमपि शक्यते।
ऑफ करोमि दिव्यं ददामि ते चक्षुः इति उच्यते किल तर्हि इदानीं जूम दिव्यं चक्षुः न ददाति अतः वयं तु सामान्याभ्यां नेत्राभ्याम् एव द्रष्टुं शक्नुमः तर्हि अस्तु अग्रे नेक्स्ट समीक्षणम् अनन्तरं संशोधनम् सम इत्युपसर्गपूर्वकात् शुद्ध शौचे धातोः लिट् प्रत्यये कृते संशोधनम् इति रूपं सिद्धि इदानीं परिशीलनम् अनुशीलनं समीक्षणम् इत्यस्य इत्येतेषां पदानाम् अपेक्षया संशोधनम् इति पदम् अनुसन्धानक्षेत्रे अत्यन्तं प्रसिद्धमस्ति पॉपुलैरिटी दृष्ट्या प्रसिद्धि दृष्ट्या यदि चिन्तयामः अनुसन्धानम् इति पदात् परं यदि किमपि पदम् अस्ति चेत् संशोधनम् इत्येव शोध कार्य करने लगे हैं इति उच्यते हिंदी भाषायां किं शोध कार्य करने लगे हैं शोध इति शब्दस्य आचार्याः वदेयुः अहं तु वक्तुं तत्र अधिकृतः नास्मि संशोधयति नाम अशुद्धम् अशुद्धस्य पदार्थस्य शुद्धीकरणम् इति अर्थे वा फिल्टर इत्यर्थेपि कदाचित् प्रयोगः स्यात् शुद्धि संपादनं शुद्धीकरणम् इत्युक्ते अशुद्धं शुद्धं संपद्यमानं करोति शुद्धीकरोति इत्यर्थः आगच्छति अत्र अस्माकं संस्कृतवाङ्मये तादृशी स्थितिः नास्ति इति चिन्तयामि प्रक्षालनम् इत्यर्थेपि अस्य पदस्य प्रयोगः वर्तते संशोधनम् इत्यस्य एवमेव स्वीक्रियतां भो किं रूढ्यर्थः एव स्वीक्रियतां रूढिरेव स्वीक्रियताम् अस्तु अन्वर्थः भवतु किञ्च रूढिरेव रिसर्च् इत्यस्मिन् अर्थे रूढिरेव स्वीकरणीया अस्तु परन्तु वाङ्मये महोदय एतादृशानि पदानि सन्ति वा इति अहं द्रष्टुम् उद्युक्तः तत् पश्यतु अवश्यं पश्यतु किञ्च तत्र इदानीम् आधुनिक अनुसन्धान दृष्ट्या आधुनिक रिसर्च् दृष्ट्या अस्माकं यानि अपि पदानि सन्ति तानि तथैव न लभ्यन्ते आमामां तदेव तदेव कश्चन आंशिकं साम्यं स्यात् कश्चन अन्वर्थः तत्र सर्वत्र भवेत् किञ्च अन्ततो गत्वा एतेषां शब्दानां प्रयोगः रूढ्याधारितः आमाम् आम् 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 अस्तु सम् इत्युपसर्गपूर्वकात् शुद्ध शौचे धातोः लिट् प्रत्यये कृते संशोधनम् इति रूपं यत् सिद्ध्यति तस्य पदस्य काव्येषु वा वाङ्मये वा कीदृशे अर्थे अस्य पदस्य प्रयोगः अस्ति इत्यपि मया दृष्टं रूढ्यर्थः स्वीकर्तव्यः एतादृश सन्दर्भेषु आचार्यैः उक्तमेव अस्ति तर्हि पापपरिहारसम्पादनार्थमपि आत्मसंशोधनम् इति उच्यते किल तर्हि संशोधनम् इति प्रयोगः अस्मिन्नपि अर्थे वर्तते परन्तु मननं चिन्तनं ध्यानम् इति अर्थः एतेषां पदानां क्वचित् तत्र नैव दृष्टः अतः तद्विषयेपि अस्माभिः अग्रे चिन्तनं करणीयं वर्तते अग्रे नेक्स्ट मोनाले मैडम समालोचनम सम आ इत्युपसर्गद्वय पूर्वकात् लोचर दर्शने धातोः युट् प्रत्यये कृते बैक मैडम समालोचनम वही पर रखिए समालोचनम सम्यक् आलोचनम इति सुचिंतनम इत्यर्थः यः विचारः लोचनम अभिव्याप्य तिष्ठति अथवा कश्चन विचारः अस्माकं लोचनम अभिव्याप्य तिष्ठति चेत् तदानीम् एतादृश प्रयोगः भवितुमर्हति समालोचनं नाम सम्यक् आलोचनं सुचिन्तनम् इत्यर्थः पाठसमालोचनम् इति प्रयोगः वर्तते अस्माकं संस्कृत अनुसंधान क्षेत्रे पाठसमालोचनम् इति प्रयोगः वर्तते इदमपि समीपार्थ द्योतकमेव भवति समालोचनम्
इति पदं। तर्हि समालोचनं, पाठसमालोचनं, पाठसमीक्षणम् इत्यादयः प्रयोगाः सन्ति। एकैकस्य पदस्य व्युत्पत्तिलभ्यः अर्थः कः, रूढ्यर्थः कः इति अस्माभिः इदानीं चर्चा क्रियते। नेक्स्ट मैडम, नेक्स्ट अन्वेषणम्। अनु इत्युपसर्गपूर्वकात् इषु इच्छायां धातोः लिट् प्रत्यये परे अन्वेषणम् इति रूपं सिद्ध्यति। इदमपि यथा संशोधनम् अनुसन्धानात् परं संशोधनम् इति पदं प्रसिद्धम्, एवमेव अन्वेषणम्, अन्वेषकः इत्यपि प्रयोगः अत्यन्तं प्रसिद्धः अस्ति, रूढो वर्तते अयं प्रयोगः अन्वेषणम् इति। परन्तु पूर्वोक्तरीत्या तत्र अन्वेषणं नाम सीतान्वेषणं, सीतान्वेषण तत्परौ इति प्रयोगः यथा अस्ति, अन्वेषणं नाम नष्टस्य अथवा हस्तच्युतस्य पदार्थस्य अन्वेषणम्, अथवा एवमपि भवितुमर्हति रन्ध्रान्वेषणम् इति अस्ति। परदोषदर्शनम् इत्यर्थेपि तत्र रन्ध्रान्वेषणम् इति प्रयोगः अस्ति। एवमेव तत्त्वान्वेषणम्, अन्वेषण इत्यपि स्त्रियामपि रूपं सिद्ध्यति। अनु उपसर्गपूर्वक इषगतौ धातोः युच् प्रत्यये स्त्रियाम् अन्वेषण इति भवति। अन्वेषण इति प्रयोगस्य तत्त्वानुसन्धानम् इत्यर्थः मया दृष्टः कुत्रचित् कोशे। अन्वेषणम् इत्यस्य नष्टस्य अथवा हस्तच्युतस्य पदार्थस्य परिशीलनम् अथवा अवलोकनम् इत्यर्थस्य प्राप्त्यर्थं क्रियमाणः प्रयासः, नष्टस्य अथवा हस्तच्युतस्य पदार्थस्य प्राप्त्यर्थं क्रियमाणः प्रयासः, अथवा अलब्धस्य पदार्थस्य प्राप्ते क्रियमाणः प्रयासः। शास्त्रे वा भवतु यस्मिन् कस्मिन् वा शास्त्रे भवतु अलब्धस्य पदार्थस्य प्राप्तये अनुसन्धाता अन्वेषणकार्यं करोति इत्यपि वक्तुं शक्यते। अतः अन्वेषणम् इति यथा तत्र इन्वेस्टिगेशन् इति प्रयोगः वर्तते आङ्ग्लभाषायाम्, इन्वेस्टिगेटर इत्यपि प्रयोगः वर्तते। अस्तु, तद्विषये अग्रे यदा रिसर्च् इति पदं स्वीकुर्मः तदानीं चर्चां कुर्मः। अन्वेषणं नेक्स्ट। एवमेव गवेषणं, गवेषण इत्यपि प्रयोगः अस्ति। गवेष अन्वेषणे धातोः णिचि युच् प्रत्यये कृते गवेषण इति तत्र रूपं भवति। अन्वेषणकारयितृत्वं सूचयति। गवेषण, गवेषणम् इत्युक्ते गोरपेक्षी इत्यर्थः। सामान्यतः अरण्येषु गावः चरन्ति किल, तस्मिन् तासां वा अन्वेषणं कर्तुं यः गच्छति सः गवेषणकार्यं करोति इति तदानीं पुरा प्रयोगः आसीत्। यथा कुशान् लाति इति कुशलः इति प्रयोगः वर्तते। इदानीं लाक्षणिकः अर्थः स्वीक्रियते, कुशलः नाम दक्षः इत्यर्थः स्वीक्रियते। एवमेव गवेषणम् इत्यस्य इन्वेस्टिगेशन् अथवा रिसर्च् इति लौकिकः अथवा रूढः अर्थः अस्माभिः स्वीक्रियते। गवेषणं, गवेषण इति प्रयोगः अपि वर्तते। नेक्स्ट अध्ययनम् इति। अध्ययनम् अधि इङ् अध्ययने ल्युट् अध्ययनमिति शब्दस्य विद्याभ्यासः, शिक्षणम्, अधिगमः इत्यादयः अर्थाः वर्तन्ते। अध्ययनम् इति प्रयोगः अपि वर्तते। भवतां पाठ्यक्रमे इमे शब्दाः सर्वादौ वर्तन्ते इत्यतः अथवा इमानि पदानि आदौ वर्तन्ते इत्यतः एतानि पदानि स्वीकृत्य मया चिन्तनं कृतम्। अध्ययनम्, अनुसन्धानं, परिशीलनम्, अनुशीलनं, समालोचनम्, अन्वेषणं, गवेषणं, संशोधनम् इत्यादयः शब्दाः अथवा पदानि भवतां पाठ्यक्रमेऽपि सन्ति इत्यतः तर्हि विद्याभ्यासः वा भवतु, शास्त्राभ्यासः वा भवतु, अधिगमः वा भवतु, शिक्षणं वा भवतु, सर्वमपि कार्यं शोधकर्मणि अथवा अनुसन्धानकर्मणि अपि भवन्त्येव। अतः यावन्ति पदानि एतावत्पर्यन्तम् अत्र प्रस्तुतीकृतानि, तानि सर्वाणि पदानि अनुसन्धावनावसरे अनुसन्धात्रे अपेक्षन्ते। अतः एतेषां पदानां विषये अत्र चर्चा
कृता वर्तते। नेक्स्ट, इदानीम् आङ्ग्लभाषायां रिसर्च इति प्रयोगः अत्यन्तं प्रसिद्धः वर्तते। री प्लस सर्च रिसर्च इति प्रयोगः तु इति तद् प्रायः बहुभिः पाठितमेव स्यात्। Research is careful and organized study or gathering of information about a specific topic. एकस्य निर्दिष्टस्य विषय विशेषस्य विषये अथवा एकस्य एकं निर्दिष्टं विषयम् आश्रित्य ससावधानं सुसंघटितं च अध्ययनं यत् क्रियते तदेव अनुसंधानं भवति। एकं विचारम् आश्रित्य अथवा ससावधानं सुसंघटितम् अथवा ससावधानं सुसंघटितरूपेण च क्रियमाणः प्रयासः नूतन विचारस्य प्राप्तये, नूतनस्य विषयस्य प्राप्तये क्रियमाणं सुसंघटितं ससावधानम् अथवा सावधानपूर्णं च अध्ययनमेव अनुसन्धानम् इति। रिसर्च इज केयरफुल एंड ऑर्गेनाइज्ड स्टडी। तत्र केयरफुल ऑर्गेनाइज्ड इति किमर्थम् उच्यते इत्युक्ते अनुसन्धानम् इति यद् भवति तद् ऑब्जेक्टिव इति ते कथयन्ति। इदानीम् अस्माकं ज्ञानेन्द्रियाणि यानि सन्ति तानि प्रमाणानि भवन्ति, परन्तु अनुसन्धानकर्मणि केवलम् एतेषां ज्ञानेन्द्रियाणामेव परमप्रमाणत्वेन स्वीकरणं न भवति, न क्रियते। तर्हि काचित् वस्तुनिष्ठप्रणाली ऑब्जेक्टिव मेथड्स इति अथवा वस्तुनिष्ठ विधयः ये सन्ति तेषाम् अनुसरणं कर्तव्यम् इति वैज्ञानिकाः कथयन्ति। तर्हि ज्ञानेन्द्रियैः चक्षुरिन्द्रियैः वा घ्राणेन्द्रियैः वा श्रोत्रेन्द्रियैः वा आप्तोपदेशैः वा यत् प्राप्यते तत् ते रिसर्च इति न कथयन्ति। तर्हि वस्तुनिष्ठ विधिमाश्रित्य सुसंघटितरूपेण एकस्य विचारस्य अथवा एकस्य विषयस्य विषये अस्माभिः क्रियमाणं यद् अध्ययनं भवति तदेव अनुसन्धानम् इति पाश्चात्येषु वेब्स्टर डिक्शनरी मध्ये अपि रिसर्च इति पदस्य अयमेव अर्थः अथवा इयमेव परिभाषा प्रदत्ता दृष्टा मया। अस्तु, अग्रे। मैडम नेक्स्ट। Careful study of a given subject, field or problem undertaken to discover facts or principles. जागरूकतया क्रियमाणम् अध्ययनम् एकस्मिन् विषये क्षेत्रे समस्याम् आश्रित्य इति। सामान्यतः रिसर्च प्रॉब्लम इति प्रयोगः पाश्चात्यदेशेषु प्रयुज्यते। भवतः शोधशीर्षकं किम् इति वयं सामान्यतः लोकव्यवहारे वयं व्यवहरामः, परन्तु पाश्चात्याः रिसर्च प्रॉब्लम इति पदस्य प्रयोगं कुर्वन्ति। रिसर्च इज डिफाइन्ड एज टू ट्रैक डाउन इंफॉर्मेशन और गेन नॉलेज अबाउट ए स्पेसिफिक सब्जेक्ट। निर्दिष्ट विषये ज्ञान संपादनम् अथवा निर्दिष्ट विषये सूचना प्राप्तिः इति उच्यते। पाश्चात्येषु तत्र डाटा इति प्रयोगः वर्तते। डाटा एनालिसिस, डाटा कलेक्शन इत्यादि। डाटा इत्यस्य विषयः इत्येव प्रयोगः शक्यः अथवा विषय सामग्री इति वक्तुं शक्यते। भवन्तः चिन्तयन्तु, इदानीं कश्चन व्याकरणशास्त्रे अथवा महाभाष्ये लौकिकन्यायाः इति विषये यदि कश्चित् अनुसन्धानकार्यं करोति, सः डाटा महाभाष्यं स्वीकृत्य ततः इन्फॉर्मेशन कलेक्ट करोति। डाटातः इन्फॉर्मेशन, इन्फॉर्मेशन तः इंस्ट्रक्शंस अथवा नॉलेज इति उच्यते किल, तद् अग्रिमं भवति। इंस्ट्रक्शंस अथवा अनुदेशन सामग्री इन्फॉर्मेशन तः नॉलेज इति। डाटा इन्फॉर्मेशन नॉलेज इति उच्यते। दत्तांशः, दत्तांशैः सूचना, सूचनाभिः ज्ञानं प्राप्यते इति उच्यते। साक्षात् तैः ज्ञानम् इति प्रयोगः न क्रियते। तर्हि डाटा कलेक्शन
डाटा इंटरप्रिटेशन एव अनुसन्धानमिति एकेन वाक्येन उच्यते। दत्तांशसङ्कलनं दत्तांशविश्लेषणमेव अनुसन्धानम् इति पाश्चात्याः वदन्ति। एकस्मिन् शास्त्रे स्वाभीष्टः अथवा स्वानुसन्धानेन सम्बद्धः विचारः अस्माभिः एकत्रीकर्तव्यः, तदेव अनुसन्धानकार्यं भवति इति पाश्चात्यानां सिद्धान्तः। नेक्स्ट अग्रे मोनाली मैडम श्रूयते वा? आवाज आ रही है? जी सर, आवाज आ रही है। नेट थोड़ा स्लो है, इसलिए मैं नेक्स्ट करने के कुछ टाइम के बाद आपको दिख रहा है। मेरा नेट स्लो है या आपका नेट स्लो है? पता नहीं अभी किसका स्लो है। श्रूयते वा? अन्ये छात्राः शृण्वन्तः सन्ति वा? हाँ सर, सम्यक् श्रूयते इदानीम्। अस्तु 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 अस्तु। दृश्यते वा पीपीटी मध्ये यदस्ति? हाँ, तदपि दृश्यते। अस्तु। शोध या अनुसंधान मानव ज्ञान को दिशा प्रदान करता है। शोध या अनुसंधान विविध विषयों में गहन और सूक्ष्म ज्ञान प्रदान करता है। शोध या अनुसंधान ज्ञान के भंडार को विकसित एवं परिमार्जित करता है। शोध इति प्रयोगः, शोध नाम रिसर्च इत्येव प्रयोगः। सामान्यतः भारतीय भाषासु शोधकार्यं संशोधनम् इति प्रयोगः वर्तते। तन्नाम लोकल लैंग्वेज मध्ये कन्नड, हिंदी, तेलुगु इत्यादिषु अनुसन्धानमिति प्रयोगस्य अपेक्षया शोधकार्यं शोधः इति प्रयोगः आधिक्येन क्रियते। अस्तं व्यस्तं च मानवज्ञानं सुव्यवस्थितं भवति। तर्हि एकस्मिन् शास्त्रे यदा कश्चित् पीएचडी कार्यं करोति तर्हि तस्य ज्ञानम् अथवा निर्दिष्ट विषये तस्य ज्ञानं निर्दुष्टं भविष्यति। तन्नाम तस्मिन् विषये सः डेप्थ स्टडी इत्युच्यते किल, गहनम् अध्ययनं करोति इत्यतः कोऽपि किमपि ज्ञातुम् इच्छति चेत् तमेव आश्रयन्ति। अथवा अस्माभिः तादृशं कार्यं करणीयम्। उदाहरणार्थम् अस्माकम् एकः आचार्यः विष्णुपुराणे अद्वैततत्त्वम् आश्रित्य अनुसन्धानकार्यम् अकरोत्। तर्हि इदानीं वयं तस्मिन् पुराणे वेदान्तसम्बद्धाः ये विचाराः सन्ति तान् वयं यत्र क्वापि पृच्छामः, सः महोदयः अथवा ते आचार्याः झटित्येव वक्तुं प्रभवन्ति, अस्मिन् सर्गे अत्र वर्तते अयं विचारः इति। तर्हि अस्माकं यद् ज्ञानं वर्तते तस्य ज्ञानस्य कृते परिष्कृतं रूपं ददाति अनुसन्धानं। तथा अस्माभिः अनुसन्धानकार्यं करणीयं भवति। तन्नाम अनुसन्धानेन एकस्मिन् शास्त्रविशेषे अथवा शास्त्रस्य विषयविशेषे अस्माकं तलस्पर्शि ज्ञानं संभवति। एवञ्च विविधेषु विषयेषु सूक्ष्मं ज्ञानं सम्पादयितुं वयम् अनुसन्धानकार्यं कुर्मः। अनुसन्धानकार्यकरणेन अस्माकं ज्ञानं व्यवस्थितं भविष्यति। अनुसन्धानेन विविधेषु विषयेषु अस्माकं या सूक्ष्मेक्षिका अस्ति अथवा यद् अस्माकं सूक्ष्मं ज्ञानम् अस्ति तद् अस्माकं तस्य सम्पादनं वयं कर्तुं शक्नुमः। गहनम् अध्ययनं वयं तस्मिन् विषये कुर्मः इत्यतः अस्माकं ज्ञानमपि परिष्कृतं भविष्यति। अस्माकं ज्ञानभण्डारस्य विकासः अपि अनुसन्धानेन भविष्यति। एकस्मिन् शास्त्रे साहित्ये वा भवतु, व्याकरणे वा भवतु, न्याये वा भवतु, शिक्षाशास्त्रे वा भवतु, अस्माकं यद् ज्ञानं वर्तते तत् परिष्कृतं भवति, परिमार्जितं भवति अनुसन्धानेन। तर्हि मानवज्ञानस्य व्यवस्थितरूपप्रदानाय विविधविषयेषु तलस्पर्शि ज्ञानसम्पादनाय अनुसन्धानं साहाय्यं करोति। अस्माभिः क्रियमाणः प्रयासः साहाय्यं करोति। अथवा अस्माकम् उदाहरणार्थम् इदानीं भवन्तः प्राक्शोधपाठ्यक्रमे सन्ति।
इतः पूर्वं भवद्भिः आचार्यस्तरे वा शिक्षाचार्यस्तरे वा केवलं स्वशास्त्रे एव अध्ययनं कृतम्। इदानीं प्राक्शोधपाठ्यक्रम माध्यमेन इतरेष्वपि शास्त्रेषु भवतां ज्ञानं तु भवत्येव, तन्नाम भवतां विकासः भविष्यति। तर्हि मल्टी इति उच्यते किल, विविध विषयेषु सामान्य ज्ञानान्विताः भविष्यन्ति भवन्तः। उदाहरणार्थं कश्चित् नैयायिकः स्यात्, तस्य साहित्यशास्त्रेपि सामान्यपरिचयः तस्य भविष्यति, व्याकरणशास्त्रेपि तस्य सामान्यः परिचयः भविष्यति, सामान्यज्ञानं भविष्यति। एवञ्च अनुसन्धानकार्यकरणेन तस्य ज्ञानभण्डारः विकसितः भविष्यति। अनुसन्धानकार्यकरणेन अयमपि लाभः वर्तते एव। नेक्स्ट, अनुसन्धानम् अथवा शोधकार्यं सामाजिक विकासेपि सहायकं वर्तते। आधुनिकेषु कालेषु अथवा साम्प्रतिके युगे यदा वयम् अनुसन्धानकार्यं सम्पाद्य बृहत् प्रबन्धमेकं विरचय्य परीक्षकस्य पुरतः अस्माकं प्रबन्धं संस्थापयिष्यामः, सः परीक्षकमहोदयः अस्य शोधप्रबन्धस्य सामाजिकोपयोगिता का इति एकं प्रश्नं प्रायः पृच्छति, अथवा व्याकरणशास्त्रस्य विकासे अस्य शोधप्रबन्धस्य योगदानं किम्, अथवा व्याकरणाध्येतॄणां वा किं प्रयोजनं भवति, साहित्याध्येतॄणां वा साहित्यशास्त्रीयेन अनेन प्रबंधेन किं प्रयोजनं भविष्यति इति वदतु इति अवश्यं वदतु। आप किसी भी विषय में शोध कार्य कीजिए, किसी भी शास्त्र के हो, आप एक प्रश्न अवश्य पूछेंगे, इस शोध प्रबंध का लोकोपयोगिता क्या है, सामाजिक उपयोगिता क्या है, इत्येषः प्रश्नः अवश्यम् आगमिष्यति। तर्हि अस्माभिः इदमपि चिन्तनीयं, सामाजिक विकासः अपि इति कश्चन अंशः अस्माभिः चिन्तनीयः। सामाजिक इत्युक्ते समाजशास्त्रं प्रति गन्तव्यम् इति नास्ति, स्वशास्त्रस्य विकासे वा तद् पूरकं भवेत्। तन्नाम अनुसंधानकार्यं चर्वितचर्वणं न भवेत् इति कथनस्य तात्पर्य। शोध या अनुसंधान से व्यावहारिक समस्याओं का समाधान होता है। व्यावहारिक समस्याः अपरिहृतानाम् एतावत् पर्यन्तं याः समस्याः न परिहृताः सन्ति, तासां समस्यानां परिहारोपायाः अपि सम्भवन्ति अनुसन्धानेन। अनुसन्धानं सार्वजनिकं न भवति, व्यक्तिगतं भवति। प्राचीनकाले यद् अनुसन्धानं भवति स्म तत्तु शुद्धम् अनुसन्धानम् आसीत्। तर्हि तादृशम् अनुसन्धानकार्यम् इदानीं न प्रचलति। अस्माकं सर्वेषामपि अनुसन्धानं कंट्रोल्ड अस्ति, नियन्त्रितम् अस्ति। देशः, कालः, परिस्थितिः एवं सर्वमपि पूर्वनिर्दिष्टं वर्तते। पूर्वनिर्दिष्ट देशे, पूर्वनिर्दिष्ट काले, पूर्वनिर्दिष्ट समयानुगुणमेव वयम् अस्माकम् अनुसन्धानकार्यम् एकस्य निर्दिष्टस्य परिसरस्य अधीने अथवा निर्दिष्टस्य मार्गदर्शकस्य अधीने एव वयं शोधकार्यं कुर्मः, अनुसन्धानकार्यं कुर्मः। पूर्वं तादृशी स्थितिरपि नासीत्। तद् यदा वैदिकलौकिक संस्कृतवाङ्मये अनुसन्धानस्य अवसराः अथवा तत्र अनुसन्धानकार्याणि इति यः विचारः वर्तते, तदा वयं चर्चां कर्तुं शक्नुमः।